सूर्यवरदस्तोत्रम् धौम्य उवाच। सूर्योर्मया भगस्त्वष्टा पोषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातृनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान् धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पोषार्कः सविता रविः
गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वानदीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान्धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पोषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च
खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान्धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च
इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरा ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान् धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरा ब्रह्मा विष्णुश्च रुद्रश्च
स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान्धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वानदीप्तांशुः शुचिः शौरिः शनैश्चरा ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः
धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा शणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान्धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पोषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरा ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च
कलिः सर्वमलाश्रयः कलाकाष्ठामुहूर्ताश्च शपायामस्तथा क्षणः संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान् धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पोषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठामुहूर्ताश्च शपायामस्तथा क्षणः
संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टम देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान् धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् सूर्योर्मया भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमाजनः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वानदीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमा वैद्युतो जागरश्चाग्निः रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च शपायामस्तथा क्षणः संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी
व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंषश्च जीमूतो जीवनारिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधात्रिनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतो रादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः संवर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमा देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयज्ञसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्महिताय भास्करम् सूर्योदये यः सुसमाहितः पठन् सपुत्रदारान् धनरनसञ्चयान् लभेज्जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य मानवः प्रकीर्तयेच्छुचिसुमना समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत् कामान् मनसा यथेप्सितान् श्रीमहाभारतान्तर्गतं सूर्यवरदस्तोत्रम् श्रीसूर्यार्पणमस्तु। ॐ श्रीसूर्याय नमः।